ॐ नित्यानन्द परमशिवोऽहम्। ॐ नित्यानन्द परमशिवोऽहम्। ॐ नित्यानन्द परमशिवोऽहम्। नित्यानन्द परमशिवोऽहम्। ॐ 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 नित्यानन्द परमशिवोऽहम्। नित्यानन्द परमशिवोऽहम्। ॐ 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 नित्यानन्द परमशिवोऽहम्। नित्यानन्द परमशिवोऽहम्। ॐ नित्यानन्द परमशिवोऽहम्। ॐ नित्यानन्द परमशिवोऽहम्। ॐ नित्यानन्द परमशिवोऽहम्। ॐ नित्यानन्द परमशिवोऽहम्। ॐ
परमशिवोऽहम् ॐ नित्यानन्द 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 परमशिवोऽहम् Nityanandam. Today, the Tirupavada Seva is being offered to Sri Ananda Venkateshwara in Adi Kailash. Tirupavada Seva is an offering of a cot full of tamarind rice. On this day, Lord Venkateshwara gives darshan with his eyes open. You can see and witness that his eyes are giving the darshan. The darshan will fall on the tamarind rice and bless the tamarind rice for all the devotees. This seva is known as the Tirupavada Seva. Along with this Naivedyam, more sweets and snacks are made and offered to Venkateshwara. We will now offer the Tirupavada Seva. नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नित्यानन्देश्वर परमशिवसमारम्भां नित्यानन्देश्वरी पराशक्तिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। ललाटे त्रिपुण्ड्रीनितिलकृतकस्तूरीतिलकः स्फुरन्मालाधारस्फुरितकटिकोपीनवसनः तदानो दुष्टारं शिरसि फणिराजं शशिकलां प्रदीपः सर्वेषाम् अरुणगिरियोगी विजयते। ओम नमोपात समस्त दुरितक्षय द्वारा भगवत श्री नित्यानंद परम शिव प्रीत्यर्थम
ममोपात्त समस्त दुरितक्षयद्वारा भगवच्छ्री नित्यानंद परम शिव प्रीत्यर्थम श्री नित्यानंदेश्वरी पराशक्ति समेत श्री नित्यानंदेश्वर परम शिव प्रीत्यर्थम च शुभे शोभने मुहूर्ते आद्य ब्राह्मणः द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे मध्य पूर्वोक्त एवं गुण विशेषेण विशिष्टायाम् अस्यां शुपतितो षडमश्नगोत्रोद्भवस्य मृगशीर्षा नक्षत्रे वृषभराशौ जातस्य बालाजी श्रीनिवासन नामधेयस्य जी गोपाल नामधेयस्य सीहच सरोजा नाम्याः बीजी रवि नामधेयस्य सुषमा एस नाम्याः जयक्षिति आर नाम्याः कौतिल्या आर नाम्याः सकुटुम्बस्य अद्य पूर्वोक्त एवं गुण विशेषेण विशिष्टायाम् अस्यां शुभतितो श्री आनंद वेंकटेश्वर स्वामी तिरुपावड सेवां च करिष्ये। ओम अपोपस्पृश्य धूरसिधूरधूर्वन्तं धूर्वतयो ओस्मान् धूर्वतितं धूर्वयं वयं धूर्वामहान्। श्री वेंकटेश्वर स्वामिने नमः। धूपमाघ्रापयामि। दीपः ओम उद्दीप्य स्वजातवेदा वग्निं निर्ऋतिममा पशुगुष्यमह्यमावह जीवनं च दिशो दश मानोहिगं चीर्जातवेदो कामश्वं पुरुषं जगदे अभिद्रदग्नागैः श्रियाम परिपातय। श्री वेंकटेश्वर स्वामिने नमः। दीपं दर्शयामि। ओम बम अमृते अमृतोद्भवे अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा। श्री आनंद वेंकटेश्वर स्वामिने नमः। अमृतं महानैवेद्यं निवेदयामि। नीराजनम् कांताय कल्याण निधये निधयेर्तिनां श्री वेंकटनिवासाय श्रीनिवासाय मंगलम्। श्रीकांताय कल्याण निधये निधयेर्तिनां श्री वेंकटनिवासाय श्रीनिवासाय मंगलम्। श्रीकांताय कल्याण निधये निधयेर्तिनां श्री वेंकटनिवासाय श्रीनिवासाय मंगलम्। आनंद वेंकटेश्वर स्वामिने नमः। कर्पूर नीराजनं संदर्शयामि। रक्षां धारयामि। ओम तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपते शं चतुष्पते। ओम शांति शांति शांतिः। सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं
यद्भूतं यच्च भव्यं हुतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं यक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अच्चरिच्छत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मयुध्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिदः कृताः देवा यद्यज्ञं तन्वानाः अभद्नं पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्ध्याताः सर्वहुतः संवृतं पृषदाज्यं पशुगुस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्ध्याताः सर्वहुतः रजसामानि जिग्निरे छन्दागुंसि जिग्निरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गावोह जिग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां शूद्रोऽजायत चन्द्रमा मनसो जातः चक्षो सूर्योऽजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोर्ध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विधन्यधास्ते धाता पुरस्तात्यमुदा जहार शक्रप्रविद्वान् प्रतिसस्रजस्ततः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः स्रजन्ते यत्र पूर्वे साद्या सन्ति देवाः अध्यः सम्भूतः पृथिव्यैरशाश्च विश्वकर्मणः समवर्तदाधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते अयनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ख्रीश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तं
इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणां तच्चंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः. Now we'll conclude the Tirupavada Seva with the blessings of Jagadguru Mahasannidhanam, His Divine Holiness Bhagavan Sri Nityananda Paramashivam and Sri Ananda Venkateshwara Swami. We offer the Tirupavada Seva and receive the blessings of Ananda Venkateshwara today. We will end with the Purna Mantra. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavasishyate. Om Shanti Shanti Shanti. Harihi Om Tat Sat. Sarvam Bhagavat Shri Nityananda Paramashiva Padukarpanamastu. Om Nityanandam.
Nityanandam. Today we are offering the Ekanta Seva at the Divine Lotus Feet of Sri Ananda Venkateshwara. The Ekanta Seva is the final Seva offered to Venkateshwara in a regular day of darshan. The Bhoga Venkateshwara, Bhoga Srinivasa, who is taken to his cot for rest, for the little rest that he gets, apart from continuously attending to the devotees and giving them blessings and darshan. Venkateshwara, Bhoga Venkateshwara, sleeps and takes rest. This is the seva offered to keep Ananda Venkateshwara to rest, keeping Venkateshwara in his bed, worshipping him with an offerings of kshira milk and offering sweet milk and puja, and finally waving him to sleep as well. Is an intimate seva, a sweet seva offered at his feet. So let us enjoy and receive the blessings of Sri Ananda Venkateshwara in this Ekanta Seva. Om Nityanandam Paramasukhadam Kevalam Jnanamurtim Dvandvatitam Gagana Sadrisham Tattvamasya Ekam Nityam Vimalamachalam Sarvadhi Sakshibhutam Bhavatitam Trigunarahitam Sadgurum Tam Namami Nityanandeshwara Paramashiva Samarambham Nityanandeshwari Parashakti Madhyamam Asmadacharya Pariyantam Vande Guru Paramparam Lalate Tripundri Nitilakrita Kasturi Tilakaha Spuranmaladhara Spuritakatiko Bhinavasanaha Tadano Dushtaram Chirasipanirajam Shashikalam Pradipas Sarvesham Arunagiri Yogi Vijayate. अथ धूपः ॐ धूरति धूर्वन्तं धूर्वतयो ओस्मान् धूर्वदितं धूर्वयं वयं धूर्वामस्वं देवानामसि दत्नितमं बभृतमं जुष्टतमं वह्नितमं देवहूतममहृतमसिर्हविर्दानं दृगंहस्वमाह्वा मित्रचक्षत्वा चक्षुषा प्रेक्ष्येर्माभिर्मा संविक्ता मात्वा हि गुंशिषम् श्री आनंद वेंकटेश्वर स्वामिने नमः धूपमाग्रापयामि ओम उद्दीप्य स्वजातवेदापग्निं निर्तिं ममापसो गुष्यमह्यमावह जीवनं च दिशो दश मानो हिगुंसीर्जातवेदो गामस्वं पुरुषं जगदे अभिद्भृदग्नागहि श्रियाम परिपातया श्री आनंद वेंकटेश्वर स्वामिने नमः दीपं दर्शयामि ॐ वं अमृते अमृतोद्भवे अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा श्री आनंद वेंकटेश्वर स्वामिने नमः नैवेद्यं निवेदयामि नीराजनम् ॐ निरञ्जनाय विद्महे निराभासाय धीमहि तन्नः श्रीनिवास प्रचोदयात् ॐ निरञ्जनाय विद्महे निराभासाय धीमहि तन्नः श्रीनिवास प्रचोदयात् ॐ निरञ्जनाय विद्महे निराभासाय धीमहि तन्नः श्रीनिवास प्रचोदयात् श्री आनंद वेंकटेश्वर स्वामिने नमः नीराजनं सन्दर्शयामि
कमलाकुचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलमत्पते शचतुर्मुखषण्मुखपञ्चमुखे प्रमुखात्किलदैवितमौलिमने शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते अतिवेल्लतया धवदुर्विषहैरनुवेल्लकृतेरपदादशतैः भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे अधिवेङ्कटशैलमुदारमतेरनताभिमताधिनताद्विनतात् परदेवतया गदितान्निगमै कमलादयितान्न परङ्कलये कलवेनुरवा वसगोपवधुः शतकोटिवृतात् स्मरकोटिसमात् प्रतिपल्लविकाद्भिमतात् सुखदात् वसुदेवसुतान्न परङ्कलये अभिरामगुणाकरदाशरथे जगदेकधनुर्धरधीरमते रघुनायक राम रमेश विभो वरदो भवदेवदया जलदे अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरुहं रजनीचरराजतमोमिहरं महनीयमहं रघुराममये सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखामयमोघशरम् अपहाय रघुद्वयमन्यमहं नत कञ्चन चातु भजे विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ अहं दूरितस्ते पदाम्भोज अहं दूरितस्ते पदाम्भोजयुग्म प्रणामेच्छयागत्य सेवां करोमि सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्वत्वं क्षमस्वत्वं शेषशैलशिखामणे with the grace and blessings of Jagadguru Mahasannidhanam, His Divine Holiness Bhagavan Sri Nityananda Paramashivam and Sri Ananda Venkateshwara, we have received the grace of Bhoga Srinivasa in Ekanta Seva. You can see he has been kept asleep tonight. And we find him
chanting his favorite shlokas. We will now conclude today's seva with the Purna Mantra. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavasishyate. Om Shanti Shanti Shanti. Harihi Om Tat Sat. Sarvam Bhagavat Shri Nityananda Paramashiva Padukarpanamastu. Om Nityanandam. Soham